सर्वेभ्यो नमस्कारः। अस्माकं अद्यतन प्रवचन कार्यक्रमे स्वागतं व्याहरामि। प्रप्रथमं वन्दे मातरं गायामः। वन्दे मातरम्, वन्दे मातरम्, सुजलां सुफलां मलयज शीतलां सस्यश्यामलां मातरं वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम् वन्दे मातरम्, वन्दे मातरम्। अस्तु, इदानीम् अस्माकं प्रार्थना श्लोकाः गायामः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ओम शांति शांति शांतिः। मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथिदेवो भव। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। धन्यवादः। अस्माकं कार्यक्रमे अहं
अस्माकं गुरुः नरेंद्र काप्रे वर्यं प्रणम्य चरणस्पर्शं कृत्वा प्रसंगस्य आरंभं करोतु इति प्रार्थयामि। महोदय नमस्कार। वागीशाद्यास्सु मनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्या स्युः तन्नमामि गजानन्। यत्कारुण्यकणस्पर्शात् मूको वाचस्पतीयति ब्रह्मोपेन्द्रशिवैर्वन्द्यां नौमितां वागधीश्वरीम्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपूजयति। सभायै नमः। वेद संस्कृति समिति द्वारा समायोजिते सदाचार स्वरूप चिंतन मालिकायाम् अद्य त्रयोदशम उत चतुर्दशम भो कुसुमं प्रति भानुवासरे अपराह्णे चतुर्वादने अनेकेभ्यः प्रान्तेभ्यः नगरेभ्यः देशेभ्यः जनाः चिन्तनार्थम् उपविशन्ति। अद्य विशेषः कः इत्युक्तौ अहं यादगिरिगुट्टा क्षेत्रे संस्कृतभारत्याः तेलंगाणा शाखया समायोजिते आयामशः प्रशिक्षणम् इत्यस्मिन् कार्यक्रमे बहूनां शिक्षकाणां ज्येष्ठानां कार्यकर्तॄणां बालानां विद्यार्थिनां भगिनीनां सह एषः समावेशः अस्ति। यथा पूर्वम् अस्माकम् एकस्मिन् वर्गे वयं गुरुकुले स्थित्वा चिन्तनं कृतवन्तः, तथा अस्मिन् अवसरे अस्माकं चिन्तनस्य देशः यादगिरिगुट्टा क्षेत्रम्। अत्र च सुरम्यः अत्यन्तं पवित्रः प्राचीनः एषः सत्पुरुषाणाम् आश्रमः। अस्मिन् आश्रमे अद्य प्रातः आरभ्य संस्कृतभारती पक्षतः आयामशः प्रशिक्षणं समारब्धम् अस्ति। अस्माकं चिन्तने गतभानुवासरे अस्माभिः यः विषयः चिन्तितः ततः अग्रे अद्य चिन्तनं भवति। गतवासरे अस्माभिः ब्रह्मयज्ञस्य अनुष्ठानं, तत्र तस्य कालः, तस्य देशः, तस्य स्वरूपं, तस्य अङ्गानि, एतत् सर्वं चिन्तितम्। आदौ इदानीं प्रासङ्गिकं यदस्ति तत् किञ्चित् विचार्य अनन्तरं वयं क्रमशः अस्माकं विषयमपि पश्यामः। इदानीम् अस्ति अपरपक्षः अथवा पितृपक्षः अथवा महालयपक्षः, एवं
प्रसिद्धः भाद्रपदमासस्य कृष्णपक्षः। अस्मिन् पक्षे सर्वेपि पितरः पितृलोकात् भूलोकम् आगत्य स्वस्व गृहेषु बन्धुगृहेषु विचरन्तः जलम् अन्नम् अन्यच्च सर्वं श्रद्धया पुत्रादयः यद्यद् अर्पयन्ति तत्सर्वं स्वीकुर्वन्ति। तत्र शरीरधारिणां भोजनम् आवश्यकं। भोजनस्य कालः मध्याह्नात् परं। दिवसस्य पंचमे भागे भोजनं भवति। दिवसस्य अष्टौ भागाः इति कृत्वा धर्मशास्त्रेषु सदाचार प्रकरणे विभज्य कर्माणि दर्शितानि। तत्र प्रथम भागे, द्वितीय भागे, तृतीय भागे, चतुर्थ भागे यानि यानि कर्माणि आचरितव्यानि भवन्ति तेषां विषये अस्माकं चिन्तनम् इतः पूर्वमेव समाप्तम्। इदानीं पंचमभागस्य कार्यविशेषेषु वैश्वदेवाख्यस्य पंचमहायज्ञात्मकस्य कर्मणः चिन्तनम् अद्य कर्तव्यमस्ति। प्रसंगेन पितृपक्षम् उद्दिश्य पितॄणां विषये पितॄणां अर्चनादि विषये कांश्चन अंशान् पश्यामः। कालविचारस्तु अस्माभिः कृतः। तच्च सूर्यः यदा कन्या राशौ प्रविशति ततः आरभ्य सूर्यः राशिद्वयं नाम कन्यामासः ततः परं तुलामासः एवं मासद्वयपर्यन्तं पितॄणां भोजनकालः इति कथ्यते। किञ्च तत्रापि मुख्यः कालः एषः अपरपक्षः, पितृपक्षः, महालयपक्षः इति। अस्मिन् पक्षे मुख्यः कल्पः अस्ति प्रतिदिनं सर्वपितॄणां तृप्तये गृहस्थः अन्नं जलं दद्यात्। तदर्थं श्राद्धविधिम् आचरेत्। प्रतिदिवसं न शक्यते, अस्माकं शक्तिः नास्ति, श्रद्धा नास्ति, अनुकूलता नास्ति, तर्हि पितुः मरणदिनं स्वीकृत्य अस्मिन् पक्षे सा तिथिः स्वीकर्तव्या। तदा सर्वपितॄणाम् आवाहनं, पूजनं, पिण्डप्रदानं, तर्पणम् एतत् सर्वं क्रियते। अनेके विशेषाः अपि तत्र सन्ति। पिता जीवति, माता नास्ति, तेषां कृते अस्मिन् पक्षे नवम्यां मातृश्राद्धं, मातृयज्ञः कर्तव्यः। अविधवा नवमी श्राद्धम् इति नाम्ना शास्त्रेषु प्रसिद्धमस्ति। तथैव यदि कश्चन अस्मत् कुटुम्बात् सन्न्यस्तः कुत्र अस्ति
कदा मृतः किमपि न जानीमः तादृशानां कृते द्वादशी तिथिः द्वादश्यां सन्न्यस्तानां कृते श्राद्धं भवति। तथैव ये शस्त्रहताः अथवा राजदण्डेन हताः अथवा अग्निदाहेन मार्गे गच्छता अपघातेन जलौ पतनेन वृक्षात् पतनेन सर्पदंशेन एवं प्रकारेण यदि केचन मृताः स्युः तर्हि तेषां कृते अस्य पक्षस्य चतुर्दशी तिथिः स्वीकर्तव्या। ज्ञातानाम् अज्ञातानां समस्त पितॄणां कृते अमावास्या अमातिथिः पक्षस्य अन्ते। तस्मात् अस्य पक्षस्य या अमावास्या सा सर्वपितृ अमावास्या इति वदन्ति। पुनः यथा पूर्णिमा दिवसे मृतानां श्राद्धं भाद्रपद शुक्ल पूर्णिमायां भवति, यद्यपि पक्षस्तु प्रतिपत्तः आरब्धो भवति तथापि पक्षे पूर्णिमा न भवति इति पूर्वस्यां पूर्णिमायामेव पूर्णिमामृतानां श्राद्धं भवति। अतः भाद्रपद पूर्णिमाम् आरभ्य एव महालय कालः आरभ्यते। पुनः यस्मिन् दिवसे शरद ऋतोः आरम्भः आश्विन मासस्य आरम्भः यस्मिन् दिवसे शारदा नवरात्रस्य आरम्भः तस्मिन्नेव दिवसे प्रातः आदौ मातामह श्राद्धम् इति कश्चन विशेषः। अस्य अर्थः येषां पुत्रः नास्ति किंच कन्या अस्ति, कन्यापुत्रः नाम दौहित्रः, तस्य मातामहः सः भवति। सः अवश्यं मातामहस्य श्राद्धं कुर्यात्। एवं प्रकारेण 17 दिनानि यावत् एषः पितृमहोत्सवः गया क्षेत्रे एषु दिवसेषु अत्यन्तं विशिष्टः उत्सवः भवति। तत्र गया नामकः कश्चन असुरः तस्मै वरं दातुं श्रीमन्नारायणः गदां धृत्वा गदायुधः सन् वनमाली गदी सः गदी तत्र आगतः आगत्य तस्मै वरं दत्तवान्। तत्र विग्रहः न भवति, केवलं गदाधरस्य पादौ एव भवतः। तस्मात् विष्णुपादे गयायां विष्णुपादेषु दत्तम् अक्षय्यमस्तु इति श्राद्धे वदन्ति। तत्र च पितॄणां मोक्षार्थं 14 देवताः गया क्षेत्रे वसन्ति। तेषां स्मरणं पितॄणाम् आनन्दाय मोक्षाय भवति इति ईशान विष्णु कमलासन कार्तिकेय वह्नित्रय इत्युक्तौ गार्हपत्याग्निः आहवनीयाग्निः अन्वाहार्यपचनः ततश्च अर्कः नाम सूर्यः रजनीशः नाम चन्द्रः गणेश्वरः नाम गणपतिः। कति संपन्नाः भो गणितं वा? ईशान विष्णु कमलासन कार्तिकेय वह्नित्रय
अर्क रजनीश गणेश्वर दश। अग्रे पुनः क्रौञ्चः नाम गरुत्मान्, अमरेन्द्रः देवराजः, कलशोद्भवः नाम अगस्तिः, अन्ते कश्यपः। एते चतुर्दश गयायां विष्णुपाद समीपे तिष्ठन्ति। ये तत्र गत्वा प्रार्थनां कुर्वन्ति, पिण्डप्रदानं तर्पणं कुर्वन्ति, तेषां पितरः तृप्ताः भवन्ति, मुक्ताः भवन्ति। एवं प्रकारेण अस्ति कश्चन विशेषः। अत्र च पुनः अस्मिन् पक्षे यदा भरणी नक्षत्रं भवति तस्मिन् दिवसे विशेषः पर्वकालः, तस्मिन् दिवसे अपि श्राद्धं भवति, काम्यश्राद्धम् अपि भवति। तथैव योगेषु वयं पञ्चाङ्गमिति वदामः। पञ्चाङ्गमित्युक्तौ तिथिः, वारः, नक्षत्रं, योगः, करणं। किञ्च सामान्यतया वयं तिथीनां, वाराणां, नक्षत्राणाम् एव स्मरणं कुर्मः। योगानां विषये, करणानां विषये अधिकं ज्ञानम्, अधिकं कार्यं न भवति। यथा नक्षत्राणि 27 संख्याकानि भवन्ति, तत्र च भरणी नक्षत्रं पितृतृप्तिकरं यमदेवत्वात्, तथैव 27 योगाः सन्ति। तेषु 27 योगेषु व्यतिपातः इति कश्चन योगः। स च योगः पितॄणां तृप्तिकरः। अतः अस्मिन् पक्षे व्यतिपात योगे अपि श्राद्धम् अवश्यं कर्तव्यम्। एवं वयं यदि हरिवंशपुराणे, गरुडपुराणे, महाभारते, भागवतपुराणे यदि पश्यामः तर्हि ते किं वदन्ति? यदा कालः अनुकूलः, यदा च सत्पात्रं लभ्यते, यदा च मनसि श्रद्धा भवति, तदा श्राद्धं कर्तव्यम्। श्रद्धया क्रियते इति श्राद्धम्। अत्र अन्यः कश्चन विशेषः। श्राद्धम् इत्युक्तौ अशुभं कर्म इति बहवः चिन्तयन्ति। तत् सर्वथा अनुचितम्, अयोग्यम्, असत्यञ्च। वस्तुतः देवतानाम् अपेक्षया ज्येष्ठाः भवन्ति पितरः। अज्ञो भवति वै बालः, पिता भवति मन्त्रदः। एवं प्रकारेण शास्त्रस्य सिद्धम्। पुनः माता पिता इत्युक्तौ मम शरीरस्य निर्मातारौ, शरीरप्रदातारौ एवम् अस्माकं भावः। सः मद्वंशे एव आसीत्, तस्य एकं नाम, एकं रूपम्, एकविधः स्वभावः, कार्यं। यथा मम शरीरं सप्तधात्वात्मकं, तथैव मातुः शरीरमपि सप्तधात्वात्मकं, तथैव पितुः अपि सप्तधातु शरीरात्मकः। को विशेषः? अस्य भावस्य समूलनाशार्थमेव वेदः स्पष्टतया आदिशति, मातृदेवो भव। अत्र भव इति मध्यमपुरुषप्रयोगः। तर्हि माता देवः इति अस्य अर्थः नैव।
माता देवः यस्य सः बहुव्रीः नाम त्वं त्वं मातरं देववत् मन्यमानो भव इत्यर्थः। नाम किं माता मनुष्यः एव पिता मनुष्यः एव इति तु दृश्यते, तत्तु सर्वे जानन्ति। किञ्च मातरि पितरि मनुष्यभावः पुत्रेण न कर्तव्यः, अपि तु तत्र देवभावः कर्तव्यः। न केवलं देवभावः अपि तु देवेभ्यः अपि एते ज्येष्ठाः श्रेष्ठाः। यतो हि देवानां मम सम्बन्धः दूरतः अस्ति, किञ्च माता पित्रोः सह मम सम्बन्धः समीपस्थः नित्यं सम्बन्धः। पुनः देवताभिः सह मम सम्बन्धः माता जनयति पिता जनयति, अहं स्वयं न जानामि। किञ्च मात्रा सह मम सम्बन्धः पित्रा सह मम सम्बन्धः जन्मतः प्रारब्धवशात् ईश्वरस्य अनुग्रहेण ईश्वरस्य विधानानुसारेण सत्यं खलु। तस्मात् देवतानाम् अपेक्षया श्रेष्ठौ ज्येष्ठौ पूज्यौ माता पितरौ भवतः। अतः एव कालिदासः देवौ वन्दे इति न उक्तवान् रघुवंशे, पितरौ वन्दे इति उक्तवान्। नाम केषां गृहीतं? पार्वती परमेश्वरौ। किं वा जगतः देवतौ वन्दे इति न उक्तवान्, जगतः पितरौ वन्दे। तत्र हेतुः एषः एव, देवानाम् अपेक्षया समीपस्थः अनुग्रहशीलः कृपालुः उदारः हितबोधी पिता भवति माता भवति। अतः जगतः पितरौ वन्दे। गीतायां पश्यामः, रमेश महोदय, 9मे अध्याये एव खलु, पिताहमस्य जगतः माता धाता पितामहः। कस्मिन् अध्याये? पुस्तकमस्ति चेत् पश्यन्तु, अहं तु 9मे इति स्मरामि। 10मे वा? पश्यतु। पिताहमस्य जगतः माता धाता पितामहः। किं वदति भगवान्? अहं सर्वेषां पिता अस्मि, अहं सर्वेषां माता अस्मि। तर्हि भगवद्वचनं सत्यम् उत असत्यम्? यदि भगवद्वचनं सत्यं तर्हि या मम माता यश्च मम पिता तो अन्यो, भगवान अन्यः, तर्हि अस्य कः अर्थः? इदम् असत्यं वा तद् असत्यं वा? कुत्रस्य? 9मे अध्याये। 9मे अध्याये एव अस्ति, पिताहमस्य जगतो माता धाता। न केवलं भगवान् वदति, अपि तु वयमपि प्रार्थनायां वदामः खलु, त्वमेव माता। सर्वे वदामः मम माता त्वमसि, मम पिता त्वमसि। अस्माभिः अङ्गीकृतं वा न वा? तर्हि पितृपूजनं पितृश्राद्धम् इत्यस्य अर्थः कः? ईश्वरस्य आराधनं। सः परमेश्वरः जगदीश्वरः सर्वज्ञः सर्वशक्तिमान् सर्वव्यापी सर्वान्तर्यामी कर्तुम् अकर्तुम् अन्यथा समर्थः सर्वतंत्र स्वतंत्रः। सः एव मम पिता, सः एव मम माता। यथा विश्वं विष्णुर्षट्कारो भूत भव्य भवत् प्रभुः इत्यादीनि सहस्राधिकानि नामानि यथा भगवतः सन्ति, तथैव मम मातुः यन्नाम अस्ति, मम पितुः यद्नाम अस्ति, तदपि भगवतः एव नाम। अहं भगवदाराधनम् एव कुर्वन् अस्मि, किञ्च भगवदाराधनं सामान्यतया देवालये
विग्रहं स्वीकृत्य अभिषेक अर्चनादिभिः क्रियते। अग्नौ विष्णवे स्वाहा, रुद्राय स्वाहा, रामाय स्वाहा, कृष्णाय स्वाहा इत्यादि अग्नौ क्रियते। किंच श्राद्धे पितुः नाम गोत्रम् उच्चार्य स्वधा इति पदेन यद्दीयते तद्भिन्नं तत् अशुभम् इति वयं चिन्तयामः। वस्तुतः तच्चिन्तनं सर्वथा अयुक्तम्। अपितु देवतानाम् अपेक्षया अपि ज्येष्ठाः श्रेष्ठाः उत्तमाः मातापितरौ भवतः। मातापित्रोः आराधनं साक्षात् भगवतः आराधनम् एव। सः परमात्मा एव मम माता, सः परमात्मा एव मम पिता, सः परमात्मा एव मम सर्वस्वम्। त्वमेव सर्वं मम देवदेव वदामः खलु। किं वयं सर्वे असत्यभाषिणः वा? शास्त्राणि असत्यानि वदन्ति वा? नास्ति खलु। समन्वयः कर्तव्यः, समन्वयः कर्तव्यः। उपनिषदः अपि किं वदन्ति? यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति इति तद्ब्रह्मा। ब्रह्म नाम किं? परब्रह्मणः लक्षणं किं? यस्मात् इदं सर्वं दृश्यम् अदृश्यं विश्वम् उत्पद्यते, यत्र च स्थितं भवति, यस्मिन् इदं सर्वं लीनं भवति तद् ब्रह्म। वेदांत शास्त्रे अथातो ब्रह्म जिज्ञासा इति प्रथम सूत्रं। द्वितीय सूत्रं किं? ब्रह्मलक्षणं जन्माद्यस्य यतः अस्य प्रपंचस्य चराचरात्मकस्य यतः यस्मात् जन्म आदि जन्म स्थितिलयाः भवन्ति तद् ब्रह्म। अनेन सिद्ध्यति एवं बहुभिः वचनैः, बहुभिः चिन्तनैः, बहुभिः विचारैः स्पष्टं भवति यत् परमात्मा एव अस्माकं गुरुः, अस्माकं माता। तस्मादेव जगन्माता जगत्पिता इति वदामः। सः एव मातृरूपेण मां जनयति, पितृरूपेण पोषयति। ईश्वरः सर्वं करोति। कथं करोति? स्वयम् आगत्य किमपि करोति वा? यथा वयं वदामः अस्य राष्ट्रस्य स्वामी कः? राष्ट्रपतिः। राष्ट्रपतिः किं करोति? किमपि न करोति। सः केवलम् आज्ञां ददाति। प्रधानमंत्री पश्यति। प्रधानमंत्री किं पश्यति? दिल्ली मध्ये तिष्ठति, कार्यालये सर्वाणि पत्राणि पश्यति, मध्ये मध्ये लोक जनैः सह सम्भाषणं करोति, अधिकारिभ्यः मन्त्रिभ्यः सूचनां प्रयच्छति। रक्षणं कः करोति? पालनं कः करोति? जनपद अधिकारी कलेक्टर। सः अपि साक्षात् आगत्य किमपि करोति वा? नैव। साक्षात् आगत्य किमपि करोति वा? न। सः आदेशेन जनान् योजयित्वा विधानं कल्पयित्वा द्रव्यं दत्वा कार्यं साधयति। एवमेव परमेश्वरः सर्वं करोति इत्यस्य अर्थः सः अस्मानेव योजयति। त्वं पिता भव, त्वं माता भव, त्वं बन्धुः भव, त्वं पुत्रो भव। एवं प्रकारेण सर्वेभ्यः सः कार्यं कारयति। एषः परमेश्वरस्य महान् विशेषः। तदर्थमेव शास्त्रेषु वदन्ति महाभाग्याद्देवतायाः। तेषां
महद्वैशिष्ट्यं भवति। अस्तु, तदेव शास्त्रेषु अपि वदन्ति, त्वामेव त्वां योगिनः चिन्तयन्ति त्वां यजन्ति च यज्वनः। श्राद्ध संदर्भः कश्चन श्लोकः। त्वां योगिनः चिन्तयन्ति त्वां यजन्ति च यज्वनः हव्यकव्यभुक् एकस्त्वं पितृदेव स्वरूपधृक्। पितृस्वरूपं धृत्वा कव्यं स्वीकरोषि, देवरूपेण हव्यं स्वीकरोषि, सर्वं भवानेव चालयति, जनयति, पालयति, रक्षति। तात्पर्यं पितॄणाम् अर्चनमित्यस्य अर्थः परमेश्वरस्य आराधनम् एव। अतः यादृशी श्रद्धा यादृशी भक्तिः देवतानां पूजने अर्चने आवश्यकी, वस्तुतः ततोपि अधिका श्रद्धा, ततोपि अधिकं प्रेम, ततोपि अधिकः प्रयत्नः पितृकर्मणि भवेत्। अत्र पितृकर्म पितृश्राद्धम् इत्यत्र माता अपि आगच्छति पितृपदेन, तदेव तस्मादेव तत्र एकशेषद्वन्द्वः इति। जगतः पितरौ वन्दे द्विवचनं, तत्र पितरौ नाम माता च पिता च पितरौ। तस्मात् तथा मा चिन्तयतु, पितृशब्देन अस्माकं तत्र सङ्ग्रहः नास्ति इति न, पितृशब्देन माता पितरौ उभौ अपि। अस्तु, एवं प्रकारेण नैमित्तिकं किञ्चिदुक्त्वा इदानीं वयं नियतं यदस्माकं चलदस्ति तत् विषयं पश्यामः। दिवसस्य पंचमे भागे यदा बहिः जले ब्रह्मयज्ञं समाप्य पितृतर्पणं कृत्वा देवर्षि आचार्य पितृतर्पणान्ते किञ्चित् दक्षिणां दत्वा गृहस्थः गृहं प्रत्यागमिष्यति। तदनन्तरं सः मध्याह्ने पुनः संध्यावन्दनं करोति, देवतार्चनं करोति। भोजनात् पूर्वं पंचमहायज्ञानाम् अनुष्ठानम् अवश्यं कर्तव्यम्। तेषां विषये पूर्वम् अस्माभिः अत्यन्तं संक्षेपतः निर्देशरूपं श्रुतम्। अद्य तत्रैव अग्रे गच्छामः। देवयज्ञः, भूतयज्ञः, पितृयज्ञः, मनुष्ययज्ञः, स्वाध्याययज्ञः, एते पंच महायज्ञाः इति प्रसिद्धाः। देवयज्ञः इत्युक्तौ देवताम् उद्दिश्य अग्नौ सिद्धस्य अन्नस्य या आहुतिः दीयते सः देवयज्ञः। नाम अस्माकं भोजनार्थं यद् अस्माभिः गृहे अन्नं सिद्धं क्रियते, अत्र अन्नपदेन सर्वेपि आहाराः, तेलुगु अन्नम् इति मा चिन्तयतु। तेलुगु मध्ये अन्नम् इत्युक्तौ केवलं चरुः एव, किञ्च अन्नम् इत्युक्तौ आहारपदार्थाः। सर्वे आहारपदार्थाः अन्नपदवाच्याः। केषाञ्चन आहारः केवलं दुग्धं भवति, केचन केवलं फलानि एव खादन्ति, केषाञ्चन आहारः मांसं भवति, केषाञ्चन आहारः गोधूमाः भवन्ति, केषाञ्चन आहारे मुद्गादिधान्यानि भवन्ति, केचन केवलं शाकादिकमेव खादन्ति। एवं प्रायः अस्माकम् आहारस्तु मिश्रः भवति।
बहूनां पदार्थानां मिश्रणेन अस्माकं भोजनं सिद्ध्यति, नाम अन्नं सिद्ध्यति। रामायणे यदि वयं पश्यामः, चित्रकूटे यदा रामः आसीत्, भरतः चतुरङ्गसेनया सह गुरुणा मात्राभिः सह रामं पुनः अयोध्यां प्रति आनेतुं प्रार्थयितुं गच्छति, प्रार्थयते च। तदानीं किमर्थं भवान् अत्र आगतः? तत्र अस्माकं पिता अस्ति खलु इति रामः वदति। ओहो, एतावत्पर्यन्तं मम अग्रजः रामः नैव जानाति पिता दिवङ्गतः इति। रामः नैव जानाति पिता दिवङ्गतः इति, इदानीं सः जानाति। तर्हि ज्येष्ठः, पितृप्रियः, धार्मिकः, अतः अवश्यं रामः पितृप्रीतये पिण्डदानं कुर्यात्। किञ्च इदानीम् अरण्ये अस्ति, अरण्ये अन्नं नास्ति, तर्हि तत्र फलाहारः। रामायणे सः प्रसङ्गः अस्ति, अत्यन्तं करुणारसपूर्णः प्रसङ्गः। कौसल्यादयः रोदनं कुर्वन्ति, वातावरणम् अत्यन्तं किं विषादग्रस्तम् अभवत्। तदानीं रामः वदति, एवं रोदनं मास्तु अम्बा, यदन्नः पुरुषो भवति तदन्नास्तस्य देवताः। स्वस्य आहारार्थं यत् अस्माभिः पच्यते अस्माकं देवतानाम् अपि तदेव निवेदनं भवति। तेषां नैवेद्यः सः एव। तस्मात् दरिद्राणां गृहे ईश्वरस्य नैवेद्यः किं भवति? सामान्यं भवति। समृद्धिमतां गृहे किं भवति? षड्रसोपेतं पंचभक्ष्यपरमान्नं भवति। तर्हि किं तत्र देवः प्रीणाति अत्र देवः नागच्छति, न प्रीणाति, एवमस्ति वा? तथा नास्ति। देवस्तु सर्वत्र समानः। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति। तस्मात् यदन्नः पुरुषो भवति तदन्नास्तस्य देवताः इति कृत्वा अस्माभिः स्वकुटुम्बपोषणार्थं यत् पच्यते तस्मात् भोजनात् आदौ देवेभ्यः आहुतिः देया, सः देवयज्ञः। तदनन्तरं भूमौ देवताभ्यः कृते यत् अन्नं दीयते सः नाम भूतयज्ञः। अनन्तरं तदेव अन्नं अतिथिभ्यः यद्दीयते सः मनुष्ययज्ञः। नित्यश्राद्धरूपेण पितृभ्यः यद्दीयते सः पितृयज्ञः। स्वाध्याययज्ञः नाम अभ्यासः, सः स्वतन्त्रः। पञ्चमहायज्ञेषु चत्वारः यज्ञाः होमसाध्याः नाम अन्नसाध्याः। पञ्चमहायज्ञः केवलं जपरूपः, केवलं तत्र मन्त्राणां जपः। एवं एते पञ्चमहायज्ञाः सर्वेपि ऋषयः वदन्ति तानेतान् यज्ञान् अहरः कुर्वीत। प्रतिदिनम् एते पञ्चयज्ञाः प्रतिगृहं भवेयुः। यत्र यत्र पाकः भवति तत्र तत्र एते यज्ञाः भवेयुः। तदर्थं
त्रीणि निमित्तानि किमर्थम् एते यज्ञाः कर्तव्याः एतेषां यज्ञानां मुख्यं फलं किं तर्हि आत्मसंस्कारार्थम् इति प्रधानं प्रयोजनम् पंचमहायज्ञानाम् अनुष्ठानेन आत्मा संस्कृतो भवति यतो हि मनुः वदति महायज्ञैश्च यज्ञैश्च ब्राह्मीयं क्रियते तनुः तनुः नाम शरीरम् इदं शरीरं महायज्ञानाम् अनुष्ठानेन यज्ञानाम् अनुष्ठानेन ब्रह्मप्राप्तियोग्यं साधनीयं गृहस्थानां कर्तव्यं धर्मः यदि साधनीयं यदि साधनीयं तर्हि तदर्थम् एते यज्ञाः अनुष्ठेयाः भवन्ति एतेषां यज्ञानाम् अनुष्ठानेन आत्मसंस्कारः भवति यथा उपनयनेन आत्मसंस्कारः भवति यथा नामकरणेन आत्मसंस्कारः भवति यथा विवाहेन आत्मा संस्कृतो भवति तथा पंचमहायज्ञैः आत्मा संस्कृतो भवति इदं प्रथमं प्रयोजनं प्रधानं प्रयोजनम् आनुषङ्गिकम् अन्नसंस्कारार्थम् अन्नशुद्ध्यर्थम् यद् अन्नम् अस्माभिः भुज्यते तत्र त्रिविधाः दोषाः भवन्ति स्वगतदोषाः संसर्गदोषाः पुनश्च संस्कारदोषाः येषां दोषाणां निवारणार्थम् अपि पंचमहायज्ञाः भवेयुः तृतीयं प्रयोजनं भवति पंचसूना दोष परिहारार्थम् सूना इत्यस्य अर्थः हिंसा सूना नाम हिंसा पंच नाम पंचविध प्रतिगृहे पंचविधा हिंसा अज्ञानतः भवत्येव जलपूरणे पिष्टपेषणादिषु अग्नितापनेन मार्जन्या तथा च कुट्टनेन उलूखले एवं पंचविधाः हिंसाः भवन्ति तस्य दोषस्यापि परिहारार्थम् एते यज्ञाः कर्तव्याः भवन्ति एतेषां विषये बहुविचारः शास्त्रेषु अत्यन्तं सूक्ष्माः अत्यन्तम् उत्तमाः नैके विचाराः सन्ति अनेके विधयः सन्ति अनेके अनुकल्पाः सन्ति यथा समयं यथा रुचि यथा मति स्वयं शास्त्राणाम् अध्ययनेन यदि वयं ज्ञास्यामः उत्तमम् अथवा प्रसंगेन एवं अपि अस्माभिः ज्ञातुं शक्यते अहं मन्ये अत्र इदानीं समयः समाप्तः तस्मात् अत्रत्यान् सर्वान् वयं इदानीं धन्यवादान् समर्प्य प्रेषयामः अत्र व्यवस्थानुगुणम् अस्माकम् इतोपि अग्रे यथा कालम् अग्रे प्रचलति अत्र ये उपविष्टाः सर्वेभ्यः धन्यवादाः महोदय धन्यवादः प्रश्नोत्तर भवतु भवतु अस्तु गतसप्ताहे अत्र वेङ्कटरामलक्ष्मी महोदयायाः पितुः एकं प्रश्नं पृष्टवान् पंचपात्रा अरिवेणं
कुत्र स्थापयामः? दक्षिणतः वा वामतः वा इति पितृकार्यसमये कुत्र स्थापनीयम्, अन्य समये कुत्र स्थापनीयम् इति तस्य प्रश्नः महोदय। तत्र एवं चिन्तयतु, ये तान्त्रिकाः प्रश्नाः तेषां प्रात्यक्षिकेण एव सम्यक् अवगमनं भवति, वचोभिः सम्यक् अवगमनं न सिद्ध्यति। तथापि सामान्यतया सर्वत्र जलपात्रं दक्षिणे भागे, यतोहि अस्माकम् अधिकानि कार्याणि अस्माभिः दक्षिणहस्तेनैव कर्तव्यानि भवन्ति। वयं कुर्मः इति कारणेन दक्षिणहस्ते एव कलशः इति सामान्यतया चिन्तयामः। तत्र यथा कुलाचारं, यथा स्व आचार्यस्य उपदेशः, यादृशश्च देशाचारः, तत्सर्वमपि अनुवर्तनीयं भवति। पुनश्च एतत् सर्वं प्रत्यक्षं दृष्ट्वा एव ज्ञेयं भवति। तत्र च स्वानुकूलता अपि भवितुमर्हति। तत्र केवलं पात्रस्थापने स्थानभेदेन कोऽपि महान् दोषः भवति इति नास्ति। अतः एवं प्रश्नाः अत्यन्तं सामान्याः। तद्विषये एतावदेव समाधानं वक्तुम् इच्छामि। अग्रे भागवतुल रामचन्द्रमूर्ति महोदय। वदतु। महोदय अनम्यूट करोतु कृपया। अनम्यूट చేసుకోండి సార్ మీరు। నమస్కారం మహోదయ। ఒకటి పుణ్యవచనం, జాతా శౌచ పుణ్యవచనం తర్వాత ఇమ్మీడియట్ గా మనం ఈ మహాలయ పక్ష తర్పణ చేసుకోవచ్చా? మంచి ప్రశ్న ఇది। ఈ ప్రశ్నానికి ఏమి అర్థమే లేదు, దీనికి సంబంధమే లేదు। ఇది ఈ కాలంలో చేయాలి, అది ఆ కాలంలో చేయాలి, మధ్యలో కూడా చేయాలి। అంటే గ్యాప్ ఏమైనా ఉండాలా అని? జాతా శౌచం తర్వాత రెండు పక్షాలు గ్యాప్ ఉండాలా? లేదు, ఏం అక్కర్లేదు, అస్సలు సంబంధం లేదు। పుణ్యవచనం కానీ మనం చేసేసుకోవచ్చు అంతే, వెంటనే। ఓకే, వెంటనే। యా, ధన్యవాదాలు। మంచి। అస్తు। ఇంకా ఎవరైనా అన్య కోపి प्रष्टुम् इच्छति चेत् कृपया आगच्छन्तु। हरि ओम्। अस्तु महोदय, समापनं कुर्मः। డాక్టర్ బాబు గారు, మీరేమైనా చెప్పాలా? ఏమి లేదు, నా వైపు నుంచి ఏమి లేదు। అస్తు, ఏవం చేత్ సమాపనం కుర్మః। అస్తు, స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహిషాః గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం లోకాః సమస్తాః సుఖినో భవంతు కాలే వర్షతు పర్జన్యః పృథివీ సస్యశాలినీ దేశోऽयं శోభరహితः ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतं सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः।
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति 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 अस्तु। धन्यवादः। डॉक्टर बाबू महोदय आगच्छन्तु कृपया। जनगणमन गायन्तु। अस्तु। जनगण मन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंध गुजरात मराठा द्राविड उत्कल वंगा विंध्य हिमाचल यमुना गंगा उज्ज्वल जलधि तरंगा। तव शुभ नामे जागे तव शुभ आशीष मागे। गाहे तव जय गाथा जनगण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। जय हिंद। जय हिंद। स्वस्ति।